श्रीपादुकासहस्रं फलपद्धतिः श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि उपाख्यातां तथात्वेन वसिष्ठाद्यैर्महर्षिभिः उपायफलयोः काष्ठाम् उपासे रामपादुकाम् निविशेय निरन्तरं प्रतीतः त्रिदशानां विभवम् तृणाय मत्वा सविधे तव देवी रङ्गभर्तुः पदलीलाकमलम् समुद्वहन्त्याः किमहं मणिपादुके त्वया मे सुलभे रङ्गनिधौ श्रियासनाथे करणानि पुनः कदर्थयेयम् कृपणद्वार दुरासिकादिदुःखैः सकृदप्यनुभूय रङ्गभर्तुः त्वदुपश्लेष मनोहरं पदाब्जम् अपुनर्भवकौतुकम् तदैव प्रशमं गच्छति पादुके मुनीनाम् अपरस्परपातिनाम् अमीषाम् अनिदं पूर्व निरूढसन्ततीनां भरतव्यसनात् भरतव्यसनात्
अनूनसीम्नाम् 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 दुरितानां मम दुरितानां मम दुरितानां मम निष्कृतिस्त्वमासीः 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 त्वदुपासन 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 सम्प्रदायविद्भिः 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 समये सात्वत समये सात्वत समये सात्वत सेविते नियुक्ताः सेविते नियुक्ताः सेविते नियुक्ताः भरतव्रतिनः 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 भवाम्बुराशिं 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 कतिचित् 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 काञ्चनपादुके तरन्ति काञ्चनपादुके तरन्ति काञ्चनपादुके तरन्ति अलमच्युतपादुके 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 यथावत् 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 भवति यच्च पदम् भवति यच्च पदम् भवति यच्च पदम् त्वदेकधार्यम् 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 इतरेतरभूषितम् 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 तदेतत् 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 द्वितयं संवननाय द्वितयं संवननाय द्वितयं संवननाय चेतसो नः चेतसो नः चेतसो नः अनन्यसामान्यतया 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 मुरारेः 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 अङ्गेष्ववाप्तेषु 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 किरीटमुख्यैः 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 पादावनित्वं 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 निजमेव भागम् निजमेव भागम् निजमेव भागम् सर्वात्मसाधारणताम् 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 अनैषीः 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 समाश्रितानाम् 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 मणिपादुके त्वाम् मणिपादुके त्वाम् मणिपादुके त्वाम् विपश्चिताम् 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 विष्णुपदेऽप्यनास्था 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 कथं पुनस्ते कथं पुनस्ते कथं पुनस्ते कृथिनो भजेरन् कृतिनो भजेरन् कृतिनो भजेरन् वासादरम् वासादरं वासादरं वासवराजधान्याम् वासवराजधान्यां वासवराजधान्यां विमृश्य
विमृश्य विमृश्य रङ्गेश्वरपादरक्षे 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 वारक्रमं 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 नूनमवारणीयम् नूनमवारणीयं नूनमवारणीयं पद्माग्रहेऽपि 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 स्पृशति प्रतीता स्पृशति प्रतीता स्पृशति प्रतीता स्थूलेन रूपेण स्थूलेन रूपेण स्थूलेन रूपेण वसुन्धरा त्वाम् वसुन्धरा त्वां वसुन्धरा त्वाम् कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।